ॐ त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः बहिस्तेभ्यः कृत्वा स्वपदशरणं मानय विभो गजेन्द्रे दृष्टं ते शरणदवदान्यं स्वपददम् न सृष्टेस्ते हानिर्यदि हि कृपयातो वसि च मां त्वयानेके गुप्ता व्यसनमिति तेऽस्ति श्रुतिपथे अतो मामुद्धर्तुं घटय मयि दृष्टिसुविमलां न रिक्तां येयाञ्चां स्वजनरतकर्तुं भवहरे कदाहं भो स्वामिन्नियतमनसा त्वां हृदि भजन् न भद्रे संसारे यनवरतदुःखेति विरसः लभेयं तां शान्तिं परममुनिभिर्या यदि गता दयां कृत्वा मे त्वं वितर परशान्तिं भवहरे विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं विधुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे हरः संहर्ता संहरतु मम शोकं सजनकं यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम् अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितः ततोऽहं भिन्नो नो कथमपि भवत्तः श्रुतिदृशा तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुम् कदाहं हे स्वामिन् जनिमृतिमयं दुःखनिबिडं भवं हित्वा सत्येन वरतसुखे स्वात्मवपुषि रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका रमन्ते यस्मिंस्ते कृतसकलकृत्या यतिवरा पठन्त्येके शास्त्रं निगममपरे तत्परतया यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान् अहं तु स्वामिस्ते शरणमगमं संसृतिभयात् यथा ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः श्रुतौ सिद्धो द्वैतः कथमपि न भिन्नोऽस्मि विधुता इति ज्ञात्वेतत्त्वे भवति च परा संसृतिलीया दतस्तत्त्वज्ञातं मयि सुघटयेस्त्वं हि कृपया अनादौ संसारे जनिमृतिमये दुःखितमना मुमुक्षुः सन् कश्चिद्भजति हि गुरुं ज्ञानपरमं ततो ज्ञात्वायं वै तुदति न पुनः क्लेशनिवहै भजेऽहं तं देवं भवति च परो यस्य भजनात् विवेको वैराग्यो न च समदमाद्या षड्परे मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम् अतः संसाराब्धेस्तरणसरणिं मामुपदिशन् स्वबुद्धिं श्रौतिं मे वितर भवंस्त्वं हि कृपया कदाहं भो स्वामिन्निगममतिवैद्यं शिवमयं चिदानन्दं नित्यं श्रुतिरितपरिच्छेदनिवहन्
त्वमर्थाभिन्नं त्वामभिरम इहात्मन्यविरतं मनीषामेवं मे सफलय वदान्यस्वकृपया यदर्थं सर्वं वै प्रियमसुधनादिप्रभवति स्वयं नान्यार्थो हि प्रिय इति च वेदे प्रविदितं स आत्मा सर्वेषां जनिमृतिमतां वेदगदितस्ततोऽहं तं वैद्यं सततममलं यामि शरणं मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती ततोऽहं किं कुर्यां न हि मम मतिः क्वापि चरति दयां कृत्वा नाथ स्वपदशरणं देहि शिवदं नगादैत्याः कीशा भवजलधिपारं हि गमितास्त्वया चान्ये स्वामिन् किमिति समयेऽस्मिन् क्षयितवान् न हेलां त्वं कुर्यास्त्वयि निहितः सर्वे मयि विभो न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम् अनन्ताद्या विज्ञानगुणजलधेस्तेन्तमगमन्नतः नापारं यायात्तव गुणगणानां कथमयं गुणवद्हि त्वां जनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्धाहमनवम्